श्रीमहागणाधिपतये नमः। आनो दिवो बृहतः पर्वतादा सरस्वती यजतागन्तु यज्ञम् हवं देवी जुजुषाना कृताजी शक्मान्हो वाचमुषदी शृणोतु। वाग्देवी महासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः। गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। रात्रि व्यख्यदायते पोरुत्रा देव्या अक्षभिः विश्वा अधिश्रियो अधिता और्वप्रा अमर्त्या निवतो देव्यो उद्वताः ज्योतिषा बाधते तमाः निरुस्वसा आरमस्कृतोषसं देव्या आयति अपेदुहासते तमाः सा नो अद्यजस्या भजन्निते यामन्नविक्ष्महि वृक्षेण वासतिं वजाः निग्रामा आसो अविक्षत निपत्वन्धो निपक्षिणाः निश्येन सश्चिदर्थिनाः यावया आवृक्या अमृगं यवजस्ते नमोर्मे अधा आनः सुतरा भव उपामापेपे शत्तमः कृष्णं व्यक्तमस्थित उषारुणे वा जातया उपाते गा इवाकारं वृढेष्वदोहितर्दिवः रात्रिस्तोमन्न जिज्ञुषे। रात्रिदेवताभ्यो नमः।